ॐ श्री परमात्मने नमः। अथ ध्यानम्। ॐ पाताय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ददामि भगवद्गीते भगद्वेषिणी। नमोऽस्तु ते व्यासविशारबुद्धे पुल्लारविन्द यतपत्रनेत्र येन त्वया भारततैलपूर्णा प्रज्वालितो ज्ञानमयप्रदीप प्रपन्यपाणिजाताय तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृततुने नमः। सर्वोपनिषदो गावो दोग्धा गोपालनन्दना पातो वत्ससुधीर्भोक्ता दुग्धं गीतामृतं महत्। वसुदेवसुतं देवं कंसचारूणवर्धनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्याग्राहवते कृपेण वहने कर्णेन वेनाकुला। अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोर्तीना खलु पाण्डवेरनदी कैवर्तका केशवा। पाराशर्यवचः सरोजममलं गीतान्तगन्नोत्कटं नानाख्यानककेशरं हरिकथा सम्बोधनाभूतितं। लोके षज्जनषट्पदेन हरः पीपीयमान्मुदा भूयाद्भारतपङ्कजं कैमला पद्मं सिनश्रेयसे। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमनुतः स्तुन्वैति दिव्यैस्तवै वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा। ध्यानावस्थिततद्गणेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। देवाय तस्मै नमः। देवाय तस्मै नमः। इति ध्यानम्।